रतन नमो तस् भगवतो अरहतो सम्मा सम्बुद्दस्स नमो तस् भगवतो अरहतो सम्मा सम्बुद्दस्स नमो तस् भगवतो अरहतो सम्मा सम्बुद्दस्स पनिदानातु पट्टाय तथागता सदस परमियो दशायुपपरमियो दश परमत परमियो दियम् समाधिं स परमियो पंचमहापरिचर्ये लोकात्तचार्यं यातात्तचार्यं बुद्धात्तचार्यन्ति तिस्सोचर्याय पश्चिमा भावे गम्भो कन्तिं जतिं अभिनिक्यमानां पदानाचार्यं बुद्धिबलाङ्के मारविजयं सब्बयोतायान पटिवेद धम्मचक्कपवत्तनं नवलोकताररम्यति सब्बेऽपि मे बुद्धगुणे अवजेत्वामेसलियापुरेतिषोपकरन्तरेषु तीयमारतिं परितं करन्तु आयस्मयानन्दतेरो वियाकरो याचितां पाठ्यपेत्वाम् कुटिसादशासेषु चक्रवालेषु देवतायासानां पपटिगणान्तियं च वेसलियापुरे रोगमनुसदुभिका सम्भूतं द्विविधं वयं क्षिपमन्तरदपेशि परितं दङ्गवनमयम् यानि दभूतानि समागतानि भूमानि वायानि वयन्तलिक्यम् सब्बे भूता सुमनभवन्तु यतोऽपि सखास शृण्वन्तु भाषिताम् तस्मै भूतनिशामेत सब्बे मेत्तं करोत मनुष्यपजायां दिवाचरतो च हरन्ति एवलिं तस्मै निरक्तो अपमत्ताम् यं जीवितां इदवायुरं वासज्ञेषु वायं रतनं पनीतं ननु समङ्गतितथागतेन इदं विबुद्धे रतनं पनीतं एतेन सस्येन सुवत्योत्वम् कयं विरगं अमतं पनीतं यदा जगसैकमुनि समाहितो न तेन धम्मेन समत्य किञ्चिदं विदं मे रतनं पनीतं एतेन सस्येन सुवत्योत्वम् यं बोधसेट् परिवन्नायिषु किं समाधिमनन्तरेकमय्यमहो समाधिन तेन समुना विजति इदं विदं मे रतनं पनीतं एतेन सस्येन सुवत्योत्वम् हे पुग्गलायाट्टशतङ्गपसत्ता चत्तारेतानि योगानि उद्यं ते दक्षिणेयो सुगतः ससावकाय ते सुदिन्नानि महत्फलानि इदं विसङ्गे रतनं पनीतं एतेन सस्येन सुवत्योत्वम् येषु पयुतमनसा दल्लेन निकुमिनो अन्वतमो ससनं प्रियम्
पतिपतयमतं विगाय लद्धमुदानि बुद्धिं वुञ्चमानम् इदं संगे रतनं पनीतं एतेन सस्येन सुवात्योतम् यतन्ति किलोपटाभियं सितोषेया चतुर्विवातेभिः असम्पकम्पियोम् ततोपामं सपुरीशं वदामि यो यर्यसच्चनियवेशपसति इदं विसङ्गे रतनं पनीतं एतेन सस्येन सुवात्योतम् हे आर्य सच्चानि विवावयन्ति गम्भीरापायेन सुदेशितानि किञ्चापि ते उन्ति बुसप्पमाता न ते वावङ्गट्टमायं अधीयन्ति इदं विसङ्गे रतनं पनीतं एतेन सस्येन सुवात्योतम् सहवासदस्सना सम्पदाया ताया सुधम्मा जहिता ववन्त्यं साकाय दिट्ठिविचिकित्सितं च शिलाम्बातं भवाय दत्ति किञ्चियम् चतुःपाये जाभिपुमुत्वा चाचि विट्टनानानि अबाबुकात्वम् इदं विसङ्गे रतनं पनीतं एतेन सस्येन सुवात्योतम् किञ्चापि शोकमं करोति पापकं कायेन वाचा युजनुदचेतसवाम् अबाबोऽसो तस्य पटिच्छदायाय बभ्वतादिष्टपादसमुत्तम् इदं विसङ्गे रतनं पनीतं एतेन सस्येन सुवात्योतम् वनपगुम्बियायतापोषितागे गिम्मानमासे पटमस्मिन् गिम्में ततोपामं धम्मवारं अदिशायिनी वनागमिं परमं हितायाम् इदं विबुद्धे रतनं पनीतं एतेन सस्येन सुवात्योतम् भरो बारो यो भरद वरारो यनोतारो धम्मवारं अदिशायिम् इदं विबुद्धे रतनं पनीतं एतेन सस्येन सुवात्योतम् कीनं पुराणं नवं नाति सम्भवं विरातचित्तायति के भवस्मि ते कीनबीजाय विरुल्लचन्दानि बाधिधीरयतयं पदीपोम् इदं विसङ्गे रतनं पनीतं एतेन सस्येन सुवात्योतम् यानि भूतानि समागतानि भूमनि वायानि वयन्तलिक्यं तथागतं देवमनुष्यपूजितं बुद्धं नमसामसुवात्योतम् यानि भूतानि समागतानि भूमनि वायानि वयन्तलिक्यं तथागतं देवमनुष्यपूजितं धम्मं नमसामसुवात्योतम् यानि भूतानि समागतानि भूमानि वायानि वयन्तलिक्यं तथागतं देवमनुष्यपूजितं संघं नमसामसुवात्योतम् एतेन
සස්සවජ්ජේන සෝතු දේවතු සබ්බදම් ඒතේන සස්සවජ්ජේන සබ්බදුක්ඛාරෝග සෝක වයන්තරය උපාදාව විනාශදෝ ඒතේන සස්සවජ්ජේන හෝතු දේ ජය මංගලන්ති